नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। यस्य निश्वसितं वेदाः यो वेदेभ्यो निर्ममे तमहं वन्दे विद्यातीर्थं सद्गुरूणां प्रमाणग्रहेण आचार्यमाणायां अस्यां व्याख्यानमालायाम् अद्यतनं चिन्तनमारभे। क्रमेण अस्माभिः चर्च्यमाने यः अस्माभिः कीदृशः विषयः दृष्टः मन्त्रब्राह्मणयोः वेदनामधेयमिति द्वेधा विभक्तस्य दैविध्यं प्राप्तस्य वेदस्य अन्यतरो यो भागः ब्राह्मणात्मकः तस्मिन् ब्राह्मणे तदपि ब्राह्मणं द्विविधं विधिः अर्थवादश्च इति तत्र विधिबोधकानां प्रामाण्यं व्यवस्थापितम् अर्थवादबोधकानां ब्राह्मणवाक्यानां प्रामाण्यशङ्का यः सुस्थिरीकृता अर्थवादवाक्यानां प्रामाण्यं नास्ति इति तत्र बहवः हेतवः उक्ताः सन्ति। आम्नायस्य क्रियार्थत्वाद् आनर्थक्यम् अददत्तानां तस्माद् अनित्यम् उच्यते शास्त्रदृष्टविरोधाच्च तथा फलाभावात् अन्यानर्थक्यात् अभागिप्रतिषेधात् अनित्यसंयोगात् एवं रीत्या बहुभिः प्रकारैः अर्थवादानां प्रामाण्यं नास्ति इति आक्षेपे कृते तस्य आक्षेपस्य समाधानबोधकं सूत्रं सिद्धान्तसूत्रम् आरब्धम्। विधिनात्वेकवाक्यत्वात् स्तुत्यर्थेन विधीनां स्युः। अर्थवादबोधकवाक्यानां पृथक् प्रामाण्यम् इति चिन्त्यते चेत् तत्र अर्थः एव नाम तेन उच्यमानस्य अर्थस्य अयुक्तत्वं भाति खलु इति क्लेशः भवेत्। किन्तु विधिना एकवाक्यतायां वाक्यतां प्राप्य अर्थवादवाक्यम् अस्मान् प्रेरयति कर्मणि। अतः अर्थवादानां फलमेव अस्ति विधिना तु एकवाक्यत्वात्। विधिना एकवाक्यता भवति अर्थवादवाक्यानां तथा एकवाक्यत्वे स्तुतिः फलं भवति। अनुष्ठेयस्य अर्थस्य अनुष्ठेयस्य कर्मणः वा स्तुतिः अर्थवादेन बोध्यते। अतः स्तुत्यर्थत्वं स्तुतिः फलं भवति। अतः विधीनां स्तुत्यर्थत्वेन विधिना एकवाक्यत्वाद् अर्थवादानां फलं भवति प्रामाण्यं भवति।
विधिना तु एकवाक्यत्वात् स्तुत्यर्थेन विधीनां स्युः विधीनां स्तुत्यर्थेन अर्थवादाः स्युः इति प्रथमं सूत्रम्। शब्दः अर्थवादानाम् अप्रामाण्यं वदति। वायुर्वै क्षेपिष्ठा देवताः इत्यादीनि वाक्यानि इत्येवमादीनाम् अर्थवादानां वायव्यग्श्वेतमालभेद इत्यादि विधिना सह एकवाक्यत्वात् अस्ति धर्मे प्रामाण्यम्। न च विधिवादस्य अर्थवादनैरपेक्ष्येन पदान्वयसम्पूर्तेः तत्र अर्थवादानां नास्ति उपयोगः इति शङ्कनीयः। विधिनैकवाक्यतायाम् अर्थवादानां प्रामाण्यमस्ति इत्युक्तं तर्हि विधेः अर्थवादनैरपेक्षा अस्ति। अर्थवादस्तावत् इदानीं ततः प्रामाण्यसिद्ध्यर्थं विधिमाकाङ्क्षते चेदपि विधेः अर्थवादापेक्षा नास्ति। किञ्च अर्थवादनैरपेक्षेणैव विधिवाक्यार्थः सम्पूर्यते इति हेतोः कुतः बलात् अर्थवादः एकवाक्यता कल्पनीया एकवाक्यतया अर्थवादानां प्रामाण्यं वर्णनीयम्। विधिः स्वतन्त्रः यः सः एव समर्थः खलु। सः भवता बलात् अर्थवादसाधनार्थम् एकवाक्यता कल्प्यते। अनपेक्षितः सः कल्पः। वाक्यत्वं कल्पनीयम् अवश्यं कल्पनीयम् इति नास्ति इति शङ्कायाः समाधानं भवति। न च विधिवाक्यस्य अर्थवादनैरपेक्षेण पदान्वयसम्पूर्तेः विधिवाक्यस्य अर्थवादनैरपेक्षेण पदान्वयसम्पूर्तेः तत्र अर्थवादानां नास्ति उपयोगः इति न शङ्कनीयम्। नयः अत्र योजना विद्यायाः पदान्वयसम्पूर्तेर्भवतिः इत्यतः अर्थवादानां प्रयोगः नास्ति तत्र इति न शङ्कनीयम्। किमर्थम्? स्तुत्यर्थत्वेन उपयुक्ताः स्युः। यद्यपि विधेः अर्थवादाकाङ्क्षा नास्ति किन्तु विधिवाक्यस्य फलमेव भवति प्रवर्तकत्वम्। अप्रवृत्तप्रवर्तनम् इत्युक्तं खलु। तर्हि पुरुषप्रवृत्तिः फलं विधिवाक्यं तादृशीं पुरुषप्रवृत्तिं तावत् अपेक्षन्ते एव विधिवाक्यानि। नाम तदर्थतयैव कृतं तदेव मुख्यं फलम्। तर्हि पुरुषप्रवृत्त्यर्थं विधिवाक्यं सा च पुरुषप्रवृत्तिः अर्थवादसापेक्षा सा च पुरुषप्रवृत्तिः अर्थवादसापेक्षा भवति। ते ह्यर्थवादाः पुरुषप्रवृत्तिमाकाङ्क्षतां विधीनां इत्यर्थत्वेन उपयुक्ताः स्युः। अतः विधेः पुरुषप्रवृत्त्यपेक्षा अस्ति। पुरुषप्रवृत्त्यर्थम् अर्थवादानां उपयोगः। कथम् उपयोगः? अर्थवादानां स्तुतिः फलम्। स्तुत्या प्रलोभितः पुरुषः तत्र प्रवर्तते विधिवाक्येन उक्ते कर्मणि प्रवर्तते इत्यतः प्रवृत्तिप्रयोजकस्तुतिपरत्वम् अर्थवादानाम्। स्तुत्या च प्रलोभितः पुरुषः तत्र प्रवर्तते। अतः केवलानाम् अर्थवादानां प्रामाण्याभावे विधिना यदा एकवाक्यता भवति विधिनैकवाक्यतायाम् अर्थवादानां प्रामाण्यम्।
एकवाक्यतापि किमर्थं कल्पनीया इति चेत् विधेः फलं पुरुषप्रवृत्तिरूपम् इति चेत् तच्च पुरुषप्रवृत्तिरूपं फलं विधिना उक्तं चेतावता न जायते फले पुरुषस्य इच्छा यदा जायते तदानीमेव फले पुरुषस्य इच्छायाः जनकः अर्थवादः भवति तत्फलविषये विषयीया इच्छा तस्यां ताम् इच्छाम् उत्पादयति ईदृशः अर्थवादः पुनः पुनः स्तुत्या एवं स्तूयते इदं फलम् इति चेत् तत्फलविषयिणी इच्छा तत्साधनत्वेन विधिवाक्ये आदरः ततः कर्मणि प्रवर्तते इत्यतः अर्थवादानां विधिना एकवाक्यतायां प्रामाण्यम् अस्ति अतः अत्यन्तं विलक्षणः दृश्यते अतः ते त्यज्यन्ताः किमर्थं तेषां साधनार्थम् एकवाक्यतायां प्रामाण्यं श्रुतिः फलम् इत्यादिकं कल्प्यते तत् त्यज्यतां भोः इति चेत् एवं न दृश्यते भोः प्रमाणबोधकम् इति चेत् यत्र प्रमाणं यत्र इदं प्रमाणमिति यत्र उच्यते तत्र अन्यतरस्य अंशस्य प्रामाण्यम् अन्यतरस्य अंशस्य प्रामाण्यं नास्ति इति न भवति तथा अध्ययनं कर्तव्यम् इति विधिवाक्यानि सन्ति वेदो नित्यमधीयताम् तद्विधिवाक्यम् स्वाध्यायोऽध्येतव्यः इति अध्ययनं कर्तव्यम् इति उच्यते किन्तु तत्रापि येषु दिवसेषु अध्ययनं न कर्तव्यमिति अनध्ययन दिनानि परिगणितानि सन्ति कश्चित् छात्रः अत्यन्तं बुद्धिमान् सर्वदा पठनेच्छावान् अहम् अनध्ययनेष्वपि पठामि मम नूतनः पाठो भवतु इति इच्छितः वयं किं वदामः भो अद्य न पठनीयं यद्यत् परिगणितं दिनमस्ति प्रतिपदिनं न पठनीयं दर्शपूर्णमासयोः अमावास्यायां पौर्णमास्यां च नूतनः पाठः न लभ्यते पठितानां भागानां पुनः आवृत्तिर्वा भवतु एवं चतुर्दशी अष्टमी सङ्क्रान्त्यादिषु न पठ्यते ग्रहणादिकं यदा सम्भवति तस्मिन् दिने न पठ्यते तत्र किं वेदेनैव उक्तं खलु तत्र शक्यते खलु अध्ययनं सम्भवति खलु तर्हि यदि अनध्याये पठने सति विद्या नश्यति इति चेत् इदं सर्वं न अङ्गीकर्तव्यं भोः पठनमेव किल विधीयते पठनं सर्वदा कर्तुं शक्यमिति क्रियते वा यदि प्रतिपदि पठति चेत् विद्या नश्यति प्रतिपत् पठनशीलस्य विद्येव तनुतां गता इति यथा वर्ण्यते अतः प्रतिपदि न पठनीयम् इति चेत् तत्रापि आदरः देयः तदपि प्रमाणभूतमेव वाक्यं स्वाध्यायोऽध्येतव्यः इति तर्हि अविरोधेन परिहारः कर्तव्यः कथं सर्वदा पठनीयं किन्तु यदा निषेधः अस्ति निषेधातिरिक्तेषु दिवसेषु पठनीयम् इति उभयोरपि प्रामाण्यं स्वीक्रियते एव न केवलम् अस्माकं पटुत्वात् विद्याग्रहणे आदरः अस्ति इत्येतावता अनध्यायबोधकानाम् अप्रामाण्यं प्रकल्प्य तस्मिन् तेषु दिवसेषु पठनमिति न क्रियते खलु उभयोरपि प्रामाण्यं स्वीक्रियते सम्प्रदाये एवमेव विधिबोधकानां प्रामाण्यम् अङ्गीक्रियते अर्थवादबोधकानां प्रामाण्यं मास्तु यतः ते अर्थवादाः एव खलु ततः न प्रेरकाः न भवन्ति इत्यतः तयोः प्रामाण्यं न वक्तव्यम् इति न
तुल्यं च साम्प्रदायिकम् अध्ययनार्थं नियमः अस्ति चेत् अध्ययनमपि क्रियते तन्निषेधबोधकनियमस्य पालनं क्रियते एव अनध्याय वर्जनादि नियमपुरस्सरं गुरुसम्प्रदायात् अध्ययनं यत् तत् साम्प्रदायिकम् तच्च विधीनाम् अर्थवादानां समानम् अर्थवादाः प्रमादतया पतिताः इति न वक्तुं शक्यते नियमेन अध्ययनादिनि वर्जनेन नियमः नियमेन पठ्यमानः यः वेदः तत्र प्रमादः जायेत किम् तत्रापि विशिष्य अर्थवादविषये प्रमादः जायते इति कथं शक्यते नैव शक्यते अतः केनचित् आक्षिप्तः प्रक्षिप्तः इत्यादि कथा नास्ति विधीनां यथा प्रामाण्यं तथा अर्थवादानामपि प्रमादपठितत्वं विधीनां प्रमादपठितत्वम् उच्यते वा नोच्यते एवम् अर्थवादानामपि प्रमादपठितत्वं न वक्तव्यम् एवं प्रमाण तेऽपि अपौरुषे वेदस्यैव भागभूताः भागत्वमापन्नाः सन्ति इत्यतः अर्थवादानाम् अप्रामाण्यम् इति न वक्तव्यम् अनध्यायवर्जनादि नियमपुरस्सरं गुरुसम्प्रदायात् अध्ययनं यत् तत् साम्प्रदायिकम् तस्य साम्प्रदायिकं विधीनाम् अर्थवादानां च समानम् तत् किं प्रमादपठितत्वात् अर्थवादाः अनध्यायी पठ्यन्ते इत्यस्य वा न दृश्यते प्रमादपठितम् इति प्रमादपठितत्वम् अर्थवादानाम् इति अङ्गीक्रियेत अयं मुख्यः भागः नास्ति प्रमादात् पठितः तर्हि अनध्यायेष्वपि अस्य पठनं स्यात् इति भवेत् किन्तु तथा न क्रियते अतः प्रमादपठितत्वमिति तत् अत्यन्तम् अन्याय्यं प्रमादपठितत्वं न वक्तुं शक्यते तस्मात् विधिवत् एतेषामपि प्रमादपाठः न भवति यथा विधिवाक्यानां प्रमादपठितत्वमिति नोच्यते एवम् अर्थवादवाक्यानामपि प्रमादपठितत्वं न भवति अतः एकवाक्यतायां प्रामाण्यं भवति इति द्वितीयः हेतुः भो अवश्यम् अस्माभिः अप्रामाण्यं साधनीयमिति शिखादेशः नास्ति अप्रामाण्यशिखादेशः नास्ति अस्माकं किन्तु विरोधात् हेतोः अस्माभिः एवं कल्प्यते इति शास्त्रदृष्टविरोधाच्च इति तृतीयं हेतुः उक्तः शास्त्रेण विरुद्धः अर्थः प्रतिपाद्यते दृष्टविरुद्धार्थः प्रतिपाद्यते शास्त्रदृष्टविरुद्धः अर्थः प्रतिपाद्यते अर्थवादेन इत्यतः अस्माद् हेतोः अप्रामाण्यं विरोधदर्शनात् इति यः तृतीयः हेतुः उक्तः अप्रामाण्ये तस्य परिहारं वर्तते शास्त्रदृष्टविरोधाच्च इत्येवम् अर्थवादेषु अनुपपत्तियुक्ता इत्याशङ्काः अप्राप्ता च अनुपपत्तिः प्रयोगे हि विरोधः स्यात् अनुपपत्तिः इति भवता किम् उच्यते तत्र कानिचन वाक्यानि उदाहृतानि तत्र अनुपपत्तिः जाता इत्युक्तम् शास्त्रविरोधः अस्ति दृष्टविरोधः अस्ति तेनं मनः अमृतवादिनी वाक् इत्यत्र दृष्टविरोधः अस्ति इत्युक्तं प्रत्यक्षविरोधः मानसंशोधनेन च वादवाद प्रतिषेधशास्त्रेण विरुद्धम् इति तत्र विरोधः नास्ति भो कथं विरोधो नास्ति इत्युच्यते किं मनः सर्वदा स्तेनं भवति वा न भवति खलु तर्हि शास्त्रविरोधः अस्ति खलु चेत् इदम् अर्थवादवाक्यम् अर्थवादवाक्ये किञ्चित् कर्तव्यत्वेन नोपदिश्यते
नाम विधिवाक्यं चेत् विधिवाक्येन यः यादृशः अर्थः उच्यते सः अनुष्ठेयः भवति। नाम प्रयोगः भवति। तस्मिन् प्रयोगे विरोधः आपादितुं शक्यते। नाम मनसा स्तेनं नाम सर्वदा मनसा स्तेनं कर्तव्यं भवति इति चेत् तर्हि अयं विरोधः इति वक्तुं शक्यते। अत्र प्रयोगः नास्ति। प्रयोगशब्देन अनुष्ठेयत्वम् उच्यते। अनुष्ठेयः इति तेनं मनः इत्येतत् शास्त्रविरोधात् जरोगतिः अप्राप्ता प्रयोगस्य अनुक्तत्वात्। अग्रिमपङ्क्तिः अस्ति न चात्र स्तेयं कर्तव्यम् इति प्रयोगः उच्यते। अत्र स्पष्टं नाम किमस्ति न किं वाक्यं किमिदं वाक्यं स्तेयं कर्तव्यं मनसा इति उच्यते वा इति नास्ति। यन्मनः तत् स्तेयम्। अस्य ज्ञानेन किं जायते ज्ञाने विरोधः अस्ति वा नास्ति। प्रयोगे चेत् विरोधः सम्भाव्यते ज्ञाने विरोधः स्तेयं मनः इत्यादौ शास्त्रविरोधात् जनुवृत्तिः अप्राप्ता प्रयोगस्य अनुक्तत्वात्। वाक् सर्वदा अनृतवादिनी भूयात् वाचा अनृतवदनमेव कर्तव्यम् इति चेत् तर्हि शास्त्रविरोधः नानृतं वदेत् शास्त्रविरोधः भवेत्। किन्तु वक्तव्यम् इति नोच्यते खलु। अतः अत्र प्रयोगः अनुष्ठेयत्वं न आचरणीयता वा अनुष्ठेयता वा न अत्र बुध्यते वस्तुस्थितिरुच्यते। स्तेयं मनः इत्यदौ प्रयोगे हि स्तेयादीनाम् उच्यमाने शास्त्रविरोधः स्यात् न चात्र स्तेयं कर्तव्यमिति प्रयोगः उच्यते। किन्तु स्तेयशब्दार्थः एव उच्यते। स्तेयशब्दाविधेयत्वेन अत्र मनः उच्यते। शब्दार्थे तु विरोधः न प्राप्तः। यतः गुणाद्यारोपेण यत्र क्वचित् अन्यस्य शब्दस्य प्रयोगः भवितुम् न च शब्दार्थः प्रयोगभूतः अनुष्ठेयत्वं नोच्यते अत्र। तस्मात् शब्दार्थवचनमात्रेण शास्त्रविरोध अभावात् अयम् अर्थवादः उपपन्ने एव। विरोधः अत्र नास्ति भोः। यदा अयम् अर्थवादः कर्तव्यत्वम् उपदिशति तदानीं विरोधः स्यात्। किन्तु अर्थवादानां कर्तव्यत्वबोधनत्वमेव नास्ति। अप्रवृत्तप्रवर्तनं तु विधीनां भवति खलु। अर्थवादानां तन् नास्ति इत्यतः नात्र प्रयोगः उच्यते इत्यतः केवलशब्दार्थे तु विरोधः नास्ति। अतः शास्त्रदृष्टविरोधाच्च इत्यत्र बहवः उक्ताः अर्थाः। मम बहूनि वाक्यानि उदाहृतानि तत्र अन्यतमस्य वाक्यस्य अर्थविवरणं कृतम् अस्यापि स्पष्टता पुनः क्रियते। तर्हि अन्ततः वा अनेन किम् उच्यते इत्यर्थः ग्रन्थे अस्ति अग्रे। अस्तु तद्रीत्या एवम् अङ्गीकुर्मः। अर्थवादानां स्तुतिपरत्वेन एक विधिवाक्येन सह एकवाक्यतायां स्तुतिः प्रयोजनम् अर्थवादवाक्यानां। सा च स्तुतिः किमर्थः इति चेत् पुरुषप्रवृत्त्यर्थः। पुरुषप्रवृत्तिः विधिवाक्यस्य मुख्यं फलम्। अतः विधिवाक्यस्य फलत्वमापन्ना या प्रवृत्तिः प्रयोजिका या स्तुतिः तादृशस्तुतिबोधकत्वम् अर्थवादानाम् इत्यतः विध्यपकारत्वमस्ति। विध्यपकारः एकवाक्यतायां भवति इत्यतः विधिनैकवाक्यतापन्नत्वात् विध्यपकारकत्वात् अर्थवादानां प्रामाण्यम् इति तदुक्तरीत्या वयं स्वीकुर्मः। किन्तु सापि स्तुतिः क्वचित् न दृश्यते अथवा अन्यत्र दृश्यते।
ननु स्तुत्यर्थेन विधीनां स्युः इति यदुक्तं तदस्ति वैयधिकरण्या स्तुत्यर्थता या उक्ता सापि अत्यन्तं वक्तुम् अशक्या इति भाति सर्वत्र यतोहि क्वचित् वैयधिकरण्यं दृश्यते वैयधिकरण्यं नाम विधिवाक्ये अन्यः पदार्थः अर्थवादवाक्ये अन्यस्य स्तुतिः यथा वेतसशाखया चावकाभिश्च विकर्षति आपो वै शान्ताः इति मन्त्रे वेतसावके विधीयते विकर्षणे करणत्वेन वेतसशाखायाः अवकायाश्च विधानं कर्षणं कर्तव्यमिति विधीयते स्तुतिः कस्य क्रियते अपां स्तुतिः क्रियते वेतसशाखया च अवकाभिश्च विकर्षति आपो वै शान्ताः इत्यत्र वेतसावके विधीयते आपश्च स्तूयन्ते इति वैदिकरण्यम् यः अर्थः विधीयते तस्य खलु स्तुतिः कार्या अत्र कर्षणं विधीयते नात्र कर्षणस्य स्तुतिः करणतया वेतशाखा विहिता न तस्या स्तुतिः स्तुतिः क्व क्रियते अपां स्तुतिः क्रियते इति अपां स्तुत्या तत्र प्रवृत्तिः वेतशाखायाः माहात्म्यं ज्ञायते वा विकर्षणस्य माहात्म्यं ज्ञायते वा तर्हि किम् अपां स्तुत्यर्थज्ञानेन कथं प्रवृत्तिः भवति पृष्ठप्रवृत्तिः नैव जायते अतः स्तुत्यर्थता इति यदुक्तम् अर्थवादानां तदपि येषु न दृश्यते इति वैयधिकरण्याशङ्कायामाह गुणवादस्तु सुशब्दः वैयधिकरण्यदोषं वारयति गुणवादो हि अत्र विवक्षितः नाम अप्रधानस्य कथनं नाम प्रधानतया स्तुतिः नास्ति चेत् अप्रधानतया स्तूयते अप्रधानतया स्तवने सति किञ्चित् जायते वा चेत् जायते यथा लोके कश्मीराभिजनः देवदत्तः कश्मीरदेशेषु स्तूयमानेषु सुतम् आत्मानं मन्यते कश्मीर इति यो देशः सः अभिजनः यत्र पूर्वैः उषितं तादृशः देवदत्तः कश्मीराभिजनः देवदत्तः तत्र देवदत्तस्यैव इति नास्ति कश्मीराभिजनः देवदत्तः कश्मीरदेशेषु स्तूयमानेषु स्तुतम् आत्मानं मन्यते एवम् अत्रापि अध्योजाते वेतसावके अप्सु स्तुतासु स्तुते एव भवतः प्रधानतया वेतसावकयोः तदुद्देशेन स्तुतिर्नास्ति इति चेदपि तयोः कारणभूताः आपः यदा स्तूयन्ते तासु अप्सु स्तुतासु एते वेतसावकेऽपि स्तुते भवतः इत्यतः गुणवादः अप्रधानतया स्तुतिः अध्योजाते वेतसावके अप्सु स्तुतासु स्तुते एव भवतः शान्ताभ्यः अद्भ्यः जातत्वात् वेतसावके स्वयमपि शान्ते सत्यौ यजमानस्य अनिष्टं शमयतः इति एतादृशस्य गुणस्य वादः अत्र अभिप्रेतः अतः अद्यो वै शान्ताः इत्येतत् अपां शान्तिः इति गुणः अभेदिततया
वेतस अप्सु याः उत्पन्नाः वेतसशाखाः अवकाश्य कारणे विद्यमानैः गुणैः कार्ये गुणोत्पत्तिर्भवति। अतः कारणे विद्यमानः यः शान्तरूपः गुणः सः कार्येऽपि भवति इत्यतः तादृशगुणविशिष्टाः वेतसशाखाः अवकाश्च यजमानस्य अनिष्टं शमयतः इत्यतः आपो वै शान्ताः इति कारणगुणस्तुतिः तया गुणस्तुत्या कार्यभूतानां कार्यत्वमापन्नानां वेतसशाखानाम् अवकानानि च शान्तत्वं भवति। तेन गुणेन यजमानस्य पापं शमयन्ति इति गुणवादः इत्यत्र अप्रधानार्थोऽपि एकः। एवं तन्निष्ठगुणः शान्त्यादिगुणः अत्र उच्यते इत्यपि योजना। अतः वैयधिकरण्यदोषस्य परिहारः गुणवादेन परिहृतः। कृत्यर्थत्वं भवति इत्युक्तं तद् कृत्यर्थत्वस्य वैयधिकरण्यं प्राप्नोति इति मध्ये आशङ्का कृता। वैयधिकरण्यस्य तु गुणवादः यत्र वैयधिकरण्यं दृश्यते तत्र गुणस्तुतिः द्रव्यस्तुतिः न क्रियते किन्तु गुणस्य स्तुतिः क्रियते इति मन्तव्यम्। तत्र अर्थवादवाक्येषु अन्यतमं वाक्यमासीत् सोरोदीद् यदरोदीत् तद्रुद्रस्य रुद्रत्वम् इति। अस्मात् वाक्यात् कीदृशः अर्थबोधः जायते तेन वा अस्माकं किं फलम् इति आकाङ्क्षायां शङ्का कृता आसीत्। तत्र उच्यते सोरोदीत् इत्यत्रापि रजतस्य पतिताश्रुरूपत्वात् रजतदाने गृहेऽपि रोदनप्रसङ्गात् बर्हिषि रजतं न देयम् इति तन्निषेधेन विधेयेन अर्थवादस्य एकवाक्यत्वम्। रजतदानस्य निषेधः विधीयते बर्हिषि रजतं न देयम्। यत्र किञ्चित् कर्तव्यत्वेन उपदिश्यते तस्य स्तुतिः क्रियते अर्थवादे। यत्र किञ्चित् निषिध्यते तत्र निषिध्यमानस्य निन्दा अर्थवादेन क्रियते। निन्दया निवृत्तिः भवति, स्तुत्या प्रवृत्तिर्भवति इति स्थितिः। तत्र सोरोदीद् यदरोदीद् इत्यत्र रोदनक्रिया अस्ति खलु। रोदनं नाम रोदने सति अश्रुबिन्दवः पतन्ति। अत्र अश्रुबिन्दवः नाम रजतस्य अस्ति। तस्य तादृशस्य रजतस्य दाने सति तादृशमेव फलम् अस्माकं पुनः प्राप्नोति। उच्यते खलु अन्यस्य सुखेच्छायाम् अस्माकमपि सुखं भवति, अन्यस्य दुःखेच्छायाम् अस्माकमपि दुःखमेव जायते इति वत् अन्यस्मै अश्रु दीयते इति चेत्, अश्रुरूपं रजतं दीयते चेत् अस्मद्गृहेषु पुनः रजतं रोदनमेव भवति। तादृशं रोदनम् अस्मद्गृहे मा भूत् इत्यर्थम्। रजतं न देयम् इत्यत्रापि रजतस्य पतिताश्रुरूपत्वात् रजतानि गृहेऽपि रोदनप्रसङ्गात् बर्हिषि रजतं न देयम् इति तन्निषेधेन निषेधबोधकेन विधेयेन अर्थवादस्य एकवाच्यत्वम्। निषेधेन सह एकवाच्यता अस्य सोरोदिति अर्थवादस्य। तथा च एकवाक्यतायां सम्पन्नायां रोदनस्य रोदनं किमर्थमत्र प्रस्तुतम् इति सम्यक् ज्ञायते। रुद्रनेत्र समुद्भूतम् इति रजतस्य रुद्रनेत्र समुद्भूतत्वं तु वदन्ति लोकेऽपि। तदपि अत्र प्रमाणं यदरोदि
तद्रुद्रस्य रुद्रत्वं रोदनकर्ता रुद्रः तत्र रोदने सति यत् नेत्राभ्यां पतितं तद् रजतं तादृशम् अश्रुरूपं रजतं बर्हिषि न देयं तद्दाने सति अस्माकमपि गृहे रोदनमेव स्यादित्यतः तादृशं वस्तु न देयम् इति निषेधः निषेधैकवाक्यतायां सर्वोऽप्यर्थः सुगमः रजतं न देयम् तत्र रजतदान अभावो रोदन अभावरूपः गुणः अत्र विवक्षितः अतः रजते समीपान्ति रोदनं भवति रजतदान अभावे रोदन अभावः भवति तेन तेन च गुणेन रजतदान निवारणरूपः विधिः स्तूयते यद्यपि रजतस्य अश्रुप्रभवत्वम् अत्यन्तमसत् तथापि यथोक्तरीत्या विधेः स्तुतिः सम्पद्यते यद् अश्रु तस्मात् रजतम् उत्पद्यते चेत् तर्हि एवं तादृशम् अश्रु एव इच्छामः इति भवेत् रजतं लभ्यते इति हेतुः तथापि किमस्ति सर्वं लोहं हिरण्यादनन्तरं रजतं मुख्यं दृष्टमित्यतः यथा हिरण्यं नीते तद्वत् रजतमपि दातुं शक्यम् इतीदृशभ्रमनिवारणाय रजतं न देयम् इत्यर्थबोधनाय अयमर्थवादः प्रसिद्धः इत्यतः रजतदाननिवारणम् अस्य फलम् तथापि यथोक्तरीत्या विधिः स्थितिः सम्पद्यते रजतदाननिवारणरूपेण विधिः स्तूयते ततः सौरोदि द्विजरोदि तद्रुद्रस्य रुद्रत्वम् इति अर्थवादस्य एवं भूति द्रष्टव्या रजतदानस्य निन्द्यत्वं प्रतिपादयति ततः तया निन्दया रजतदानं न कर्तव्यम् इति दाने दानं विधीयते तस्य दानं रजतदानभिन्नं देयं द्रव्यं रजतं न स्यादिति अनेन अर्थवादेन ज्ञायते इति प्रतिपादितम् तत्रैव अन्यदपि उक्तं शङ्काग्रन्थे आत्मनवभाम् उदखिलत् इति इदं कथं सम्भवति इति प्रश्नः तस्य प्रश्नस्य समाधानं वक्तुम् आरभते भाष्यकारः यः प्रजाकामः पशुकामः स्यात् सः एतं प्राजापत्यम् अजं सूपरमालभेत इत्ययं विधिः प्रजापतिव्यपोच्छेदेन स्तूयते प्रजापतिं देवताम् उद्दिश्य यदा यागः क्रियते तदानीं सूपरः पशुः नाम सूपरशब्दस्य शृङ्गरहितः इत्यर्थः शृङ्गरहितः पशुः आलब्धव्यः अतः यः प्रजाकामः पशुकामः स्यात् स एतं प्राजापत्यमजं सूपरम् आलभेत इति विधिः किमर्थं सूपरस्य आलम्बनं कर्तव्यम् इति चेत् तदर्थम् अर्थवादः उक्तः यस्मात् प्रजापतिः स्ववपामपि उच्छिद्य अग्नौ प्रहृत्य ततो जातं सूपरम् अजम् आत्मार्थमालभ्य प्रजाः पशुश्च लब्धवान् तस्मात् प्रजापतिसम्पादकोऽयं सूपरः इति सूपरगुणस्य वादः अत्र विवक्षितः वृष्टिकाले
सृष्टिः कथं कृता इति चेत् आदावग्नौ किञ्चित् द्रव्यं देयमिति हेतोः आत्मभिन्नस्य अन्यस्य कस्यापि अभावात् केन यागः कर्तव्यः इति विचिन्त्य आत्मनः एव वपाम् उत्खिद्य निष्कास्य अग्नौ समर्पितवान् प्रजापतिः। ईदृशप्रयासेन तेन किं लब्धम् इति चेत् सूपरनामः सूपरगुणविशिष्टा अजा लब्धा तेन अजः लब्धः जात् यागेन लब्धः यः सूपरगुणविशिष्टः अजः तेन पशुना पुनः यागं कृतवान्। तथा सति स्तुतायाः स्तुतायाः देवतायाः प्रसादात् प्रजासृष्टिः प्रजानां सृष्टिः सम्पन्ना इत्यतः प्रजाकामः नाम प्रजापतिरपि प्रजाकामः सन् सूपरनामकयागेन यागं कृतवान् इत्यतः यः कश्चित् पशुकामः प्रजाकामश्चेत् तत्र पशुः सूपरः स्यात् शृङ्गरहितः स्यात् इति सूपरगुणस्य वादार्थं बोधनार्थं तत् प्रसङ्गे किमर्थं सूपरः कथमागतः सूपरस्य यागः सूपरनामः सूपरानन्तरं तेन आत्मनः स्वयमेव उद्दिश्य यागं कृत्वा प्रजालाभः जातः। यस्मात् प्रजापतिः स्ववपामपि उत्खिद्य अग्नौ प्रहृत्य ततो जातम् अग्नेर्जातम् सूपरम् अजम् आत्मार्थमालभ्य आत्मा प्रजापतिः आत्मने आत्मार्थं तं सूपरमजम् आलभ्य प्रजाः पशूश्च लब्धवान्। तस्मात् प्रजादिसम्पादकः अयं सूपरः इति सूपरगुणस्य वादः अत्र विवक्षितः। नाम सूपरस्य उत्पत्तिकथनार्थम् इयम् अर्थवादः आरब्धः। अतः प्रजाकामः सूपरमजम् आलभेत इति विषयः अत्र उच्यते चेतः यः प्रजाकामः पशुकामः स्यात् स एतं प्राजापत्यमजं सूपरमालभेत इति विधिना एकवाक्यतायाम् अस्यापि अर्थवादस्य प्रामाण्यमस्ति अर्थोक्तमस्ति इति अर्थः अत्र बोध्यते। इति समाधिः तत्रैव अन्यदपि उदाहरणं तेन दर्शितं शङ्काकाले देवाः देवयजनमध्यवसाय दिशो न प्राजानन् इति इतः अयमर्थः देवानां दिग्ज्ञानं नास्ति वा इति यः प्रश्नः तद्विषये उच्यते आदित्यप्रायणीयश्चरुः इत्येष विधिः दिशो न प्राजानन् इत्यनेन दिङ्मोहेन स्तूयते। यत् इयम् अदितिः देवता दिङ्मोहमप्यपनीय दिग्विशेषं ज्ञापयति तदा बहुविधकर्मसमुदायरूपे सोमयागे
अनुष्ठानविषयं भ्रमम् अपनेति इति किमु वक्तव्यम् इति अदितिदेवतागतस्य गुणस्य वादः अत्र विवक्षितः। अतः दिङ्मो अपरिणार्थमपि अदिति चेत् महति सोमयागे यद्यत् कर्तव्यं तत्सर्वं बोधयितुं सिद्धा अदितिः इति अदितेः स्तुतिः। बहुविध कर्म समुदाय रूपे सोमयागे अनुष्ठान विषयं भ्रमम् अपनयति इति किमु वक्तव्यम्? अत्यल्पं दिग्मोहोऽपि अपनयति चेत् महति क्लेशे सम्पन्ने अदितिः तादृशमुपकारं न करोति वा? इति अदितेः स्तुतिः अत्र उच्यते। अतः अदितेः स्तुत्यर्थं देवानां दिग्मोहः इत्यादि वर्ण्यते। तत्रापि पुनः पृच्छन्ति तदर्थं स्वकीयवपोत्खेदनं कृतमिति पश्यामश्चेत् अत्र अदितिस्तोतव्या इति चेत् देवाः दिशो न प्राजानन् इति वक्तव्यं वा? एवमेव एवं देवानामपि भ्रमोपनयति अदितिः इति चेत् किं मनुष्याणाम् इति स्तुतिरस्ति एव। किन्तु अन्यथापि स्तुतिः कर्तुं शक्यते खलु। साक्षात् पूर्वविषये स्तुतिः कार्या आत्मनः उपोत्खेदादिकं किमर्थं वर्ण्यते इति चेत् तत्रोच्यते कथञ्चित् स्तुतिः वर्णनीया इति अस्माकम् अभिप्रायः। सा स्तुतिः तद्धेतुकतया क्रियते वा अविद्यमाना क्रियते वा इति अन्यादिशु तदेव उच्यते स्वकीयोपोच्छेदः देवयजनाध्यवसनमात्रेण दिग्मोहस्य इत्युभयम् अस्तु वा मा वा? वस्तुतः स्वकीयो उपोच्छेदः कृतः वा? तेषां देवानां दिग्मोहः अस्ति वा न वा इत्यादिकम् अस्माकं प्रधानम्। सर्वथापि स्तुतिपरत्वम् अभ्युपगच्छताम् अस्माकं न किञ्चित् धीयते। अर्थवादानां स्तुतिः प्रयोजनं। सा स्तुतिः स्तुतिपरत्वम् अर्थवादानां चेत् सा कथञ्चित् स्तूयते। कथञ्चित् चेत् अविद्यमानमपि स्तूयते वा इति चेत् उच्यते एव शिखाते वर्धते वत्स गुरुचीं श्रद्धया इत्यादौ अविद्यमानेनापि अर्थेन लोके स्तुतिदर्शनात्। गुरुचीं कषायम् इति चेत् शिखा वर्धते इति उच्यते। वस्तुतः शिखा वर्धते वा? शिखावर्धनहेतुत्वं गुरुचीपिपानस्य अस्ति वा इत्यादिकं चेत् अस्य पानम् इदानीं कर्तव्यम् अनेन पातव्यम् इत्येतावत् अस्माकं तदर्थम् अस्माभिः किञ्चित् उच्यते इतिवत् अदितिस्तोतव्या ऊपरस्य स्तुतिः कार्या इत्येतावत् प्रधानम्। अतः आत्मोपोत्खेदादिकं न सम्भवति न कृतम् अविद्यमानम् उच्यते इति भवान् आपादयति चेत् अस्माकं क्षतिः नास्ति। अस्माकं स्तुतिः फलं। सा स्तुतिर्भवति चेत् पर्याप्ता। शिखाते वर्धते वत्स गुरुचीं श्रद्धया पिब इत्यादौ अविद्यमानेनापि अर्थेन लोके स्तुतिदर्शनात्। अतः तत्रापि अविद्यमानम् अर्थमादाय स्तुतिः क्रियते एव। अत्यन्तं न निराक्रियते, किन्तु तेन यदि आपादनं कर्तुम् इच्छति चेत् तद् विफलं भवति। यतः स्तुतिरस्माकं फलं तद्धेतुकतया तत्र तदर्थं यद्यदुच्यते तत् न सम्भवति, तत्र प्रमाणं नास्ति इत्यादयः ये आक्षेपाः तेषु अस्माकं श्रद्धा नास्ति। तन्नास्ति चेदपि स्तुतिर्भवति खलु इत्येतावत् अस्माकं प्रधानम् इति शास्त्रदृष्टविरोधात् गुणवादविषये सर्वत्रापि गुणस्य स्तुतिः क्रियते अर्थवादेन। अतः अर्थवादानां प्रामाण्यं भवति, व्यतिरेकवाक्यता भवति। तत्रैव स्तेनं मनः इत्युभये अपि पुनः द्वितीयं समाधिं वदति। तदनु वयं श्वः चिन्तयिष्यामः। यस्य निश्वसितं वेदाः यो वेदेभ्यो किलं जगति निर्भवे तमहं वन्दे विद्यातीर्थमहेश्वरम्। ओम शांति शांति शांति। हरि ओम तत्सत्।
श्रीरामकृष्णार्पणमस्तु। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।